ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। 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 ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्।
ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्।
ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात् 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 ॐ भृगुनन्दनाय विद्महे
शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्। ॐ भृगुनन्दनाय विद्महे शुक्रदेवाय धीमहि तन्नः शुक्रः प्रचोदयात्।